भूमिं विश्वतो भूत्वा यः इष्टं दशाङ्गुलम पुरुष एवेदगुं सर्वं यत् भूतं यच्च भव्यं उदमृतं तस्येशानु यदन्येनातिरोहति एतावानस्य महिमा अतो जायायं सः पुरुषः पदस्य विश्वा भूतानि त्रिपादस्या मृतं दिवे त्रिपादुर्दौद्यै पुरुषः पादस्य हा भवात् पुनः ततो विश्वं विक्रमस्य शासनानशने अभि तस्माद्विराडदायतः विराजोऽधिपुरुषः सजातोऽत्यरिच्यत पश्चात् भूमिमथोक्तः तस्माद्दस्वा अजायन्त ये केषु भयागताः रवोहजज्ञे तस्मात् तस्माज्जातादावयः यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकमहिमानं सतन्तं यत्र पूर्वे सद्याः सन्ति देवाः। ॐ सुमुखश्चैकदन्तश्च वकुलो वजकर्णकः लम्बोदरश्च विकटो विघ्ननाशविनायकः धूम्रकेतुर्गणाध्यक्षो गजाननः द्वादशेतानि विद्यारम्भे विवाहे च प्रवासे निर्गमे तथा सङ्ग्रामे सङ्गतेश्चैव तस्य न जायते। वक्रतुण्डं महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु।